ईपीजी पाठशालायाम् अत्र भवतां समेषां स्वागतम् अभिनन्दनं च। मम नाम डॉक्टर विष्णुपद महापात्र अस्ति। अत्र श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्याय वैशेषिक विभागे सहाचार्य रूपेण कार्यरतो अस्मि। मत्कृते निर्धारित विषय वर्तते अख्यपादीय न्याय दर्शनम्। तत्र पूर्वस्मिन् पाठ्यक्रमे अस्माभिः पाठितः न्याय दर्शनस्य वैशिष्ट्यं, तत्र च आचार्याणां सूत्रकाराणां परिचयः, एतद् विषयम् अधिकृत्य अस्माभिः पूर्वपाठ्यक्रमे अत्र चर्चा उपस्थापिता। सम्प्रति तु न्यायदर्शनस्य विद्यते यः खलु सूत्रग्रन्थः न्यायसूत्रम्। तत्र न्यायसूत्रे आह्निकानां प्रकरणानां च यद् महत्त्वं विद्यते तद् अद्य अस्माभिः पाठ्यते, अध्याप्यते, अधीयते च। तत्र इदम् अवधातव्यं, न्यायदर्शनस्य सूत्रकारः वर्तते महर्षि अख्यपाद गौतमः। तेषां सूत्रकाराणां जो हि सूत्रग्रंथ विद्यते, तत्र सूत्रग्रंथे 5 अध्यायाः सन्ति। प्रत्येक अध्यायेषु आह्निकद्वयं विद्यते। तम् आहत्य अत्र सूत्रग्रंथे नाम 5 न्यायसूत्रग्रंथे 10 आह्निकानि विद्यन्ते। तत्रापि एवमपि अवधातव्यं, न्यायसूत्रग्रंथे 28 सूत्राणि विद्यन्ते। सर्वम् आहत्य 84 प्रकरणानि अपि तत्र विद्यन्ते। 69 पदानि विद्यन्ते। अक्षराणि च 85 अक्षराणि तत्र विद्यन्ते। अर्थात एतेन ज्ञायते अत्र न्यायसूत्रग्रन्थे मुख्यतः 5 अध्यायाः सन्ति। तत्र प्रत्येक अध्याये आह्निकद्वयं विद्यते। यानि च प्रकरणानि तत्र विद्यन्ते, तत्र के विषयाः महर्षिभिः प्रतिपादिता तं विषयम् अधिकृत्य अत्र किंचित उपस्थाप्यते। तत्र न्यायदर्शनस्य अभिधेयं यत् तत्त्वं विद्यते, तत्र प्रमाणमेव मुख्यं, प्रमेयमपि मुख्यम्। अन्ये जे पदार्था, अर्थात न्यायसूत्रे प्रथमसूत्रस्य निर्वचनावसरे महर्षिभिः अख्यपादैः तत्र प्रथमसूत्रम् इत्थम् उद्घोषितं, प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास छलजाति निग्रह स्थानानां तत्वज्ञानात् निःश्रेयसादिगमः। एतेन ज्ञायते प्रमाण पदार्थतः निग्रह स्थान पदार्थं यावत् नैयायिकैः 16 पदार्थाः स्वीक्रियन्ते प्रमाणादि भेदात्। तत्र न्यायदर्शनस्य प्रथमम् अभिधेयं तत्त्वं विद्यते प्रमाणं, तदनन्तरं च प्रमेयम्। अन्ये जे संशयादय पदार्थाः सन्ति ते तु प्रमाण उपयोगित्वेन विद्यन्ते। अर्थात संशयाद आरभ्य ये 14 पदार्थाः अवशिष्टाः सन्ति ते प्रमाण उपयोगित्वेन अत्र परिगणिताः सन्ति।
तत्र प्रमाणम अंतरा प्रमेयस्य सिद्धि न भवति इति कृत्वा आदौ प्रमाण शब्दस्य उल्लेखः सूत्रकारैः गौतमैः अत्र अभिहितः। यद्यपि प्रमाणस्य मंगलार्थकत्वेपि प्रयोगः विष्णुसहस्रनामादि ग्रंथेषु दृश्यते, तथापि अत्र प्रमाकरणं प्रमाणं वा प्रमीयते अनेन इति प्रमाणम् इति करणव्युत्पत्त्या वा भवतु, प्रमीयते इति प्रमाणम् इति भावव्युत्पत्त्या वा भवतु, अत्र वस्तुसापेक्षतया करणार्थे भी ग्रहणं कर्तव्यं, भावार्थे भी प्रमाणं प्रमा इत्यर्थोपि अत्र ग्रहीतुं शक्यते। तच्च प्रमाणं न्यायमते चतुर्विधं भवति उक्तं च सूत्रकारेण प्रत्यक्षानुमान उपमान शब्दाः प्रमाणानि। तत्र प्रत्यक्षम् अनुमानम् उपमानं शब्द इति भेदात् यत् प्रमाणस्य चातुर्विध्यं सूत्रकारैः प्रतिपादितं, तत्र अनुमानं स्वार्थ परार्थ भेदेन द्विविधमपि भवितुमर्हति, परन्तु सूत्रकारैः तत्पूर्वकम् अनुमानं त्रिविधं पूर्ववत् शेषवत् सामान्यतो दृष्टञ्च इति सूत्रमाध्यमेन अनुमानस्य त्रैविध्यम् उपपादितम्। एवञ्च शब्दस्यापि दैविध्यं दृष्टादृष्टभेदात् तै उपपादितं। तत्सर्वम् आहत्य तत्र प्रथम प्रकरणे तैः प्रमाणस्य प्रतिपादनं कृतं। न्यायमते प्रमेयं द्वादशविधं विद्यते। आत्मशरीरेन्द्रियार्थ बुद्धि मन प्रवृत्ति दोष प्रत्यभाव फल दुःखापवर्गास्तु प्रमेयम् इति सूत्रे प्रमेयस्य द्वादश प्रकारकत्वं तैः उद्घोषितम्। अनुमानस्य यद् दैविध्यम् अस्माभिः उच्यते स्वार्थ परार्थ भेदेन, तत्र परार्थानुमानं स्वरूपनिष्पादकंगत्वेन फलसंरक्षकत्वेन च ग्रहीतुं शक्यते। तत्र स्वरूपनिष्पादकंगत्वेन न्यायपूर्वांगम् अर्थ संशय प्रयोजनं दृष्टान्त इति पदार्थत्रयाणां, न्यायत्वेन अवयवानां, न्यायाश्रयत्वेन सिद्धान्तस्य, न्यायोत्तरांगत्वेन तर्कनिर्णयस्य ग्रहणं भवितुम् अर्हति। फलसंरक्षकत्वेन बाद जल्प वितंडा हेत्वाभास छलजाति निग्रहस्थानानां पदार्थानां ग्रहणं भवितुम् अर्हति। तत्र एतत् सर्वं मनसि निधाय एवं वक्तुं शक्यते, चतुर्विधेषु प्रमाणेषु अनुमानस्य दैविध्यं स्वार्थं परार्थं चेति। तत्र परार्थानुमानं तावत् व्याप्त्यनुभवशून्यानाम् इतरेषाम् अपि अनुमित्युत्पादकतया प्रमाणेषु असाधारणं स्थानं भजते। एतदेव न्यायपदेन अभिधीयते। तस्य स्वरूपनिष्पादनोपयोगिनः सप्तपदार्थाः संशयप्रयोजनदृष्टान्तसिद्धान्त अवयवतर्कनिर्णयाः तत्त्वनिर्णयात्मकस्य न्यायफलस्य संरक्षणोपयोगिनः सप्तपदार्थाः भवन्ति बाधजल्पवितण्डा हित्वाभास छलजातिनिग्रहस्थानानि चेति। दशानाम् आह्निकानां परिचयस्य निर्वचनवेलायाम् इत्थं वक्तुं शक्यते, न्यायशास्त्रं पञ्चाध्यायात्मकं, तत्र प्रत्यध्यायम् आह्निकद्वयम् आहत्य दश आह्निकानि भवन्ति। तेषु आह्निकेषु प्रमाणप्रमेय संशय प्रयोजन प्रवृत्तयः 16 पदार्थाः निरूप्यन्ते। ते च पदार्थाः प्रथमसूत्रे अख्यपादेन निर्दिष्टा। प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्त अवयव तर्क निर्णय बाद जल्प वितण्डा हित्वाभास छलजाति निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसादिगमः इति। दशसु आह्निकेषु प्रतिपाद्याः विषयाः सन्ति। तं विषयम् अंगीकृत्य अत्र किञ्चित् उपस्थाप्यते। तत्र प्रथमाध्यायस्य प्रथमाह्निके प्रमाणादि पदार्थानां लक्षणं प्रतिपादितं विद्यते। द्वितीयाह्निके बादादि सप्त पदार्थानां लक्षणं विद्यते। द्वितीयाध्यायस्य प्रथमाह्निके संशयस्य परीक्षा, प्रमाणचतुष्टयस्य परीक्षा, तत्र अप्रामाण्य शंका तादृशशंकायाः निराकरणं च विद्यते। द्वितीयाध्यायस्य द्वितीयाह्निके अर्थापत्यादेः चतुर्षु प्रमाणेषु
कथम अंतर्भावः तस्य विचारः तत्र विद्यते। तृतीयाध्यायस्य प्रथमान्निके आत्मादिप्रमेयचतुष्टयस्य परीक्षणं विद्यते। तृतीयाध्यायस्य द्वितीयान्निके द्वयोः प्रमेययोः नाम बुद्धिमनसो निरूपणं विद्यते। चतुर्थाध्यायस्य प्रथमान्निके प्रवृत्त्यादिप्रमेयषटकपरीक्षणं विद्यते। चतुर्थाध्यायस्य द्वितीयान्निके दोषनिमित्तकत्वनिरूपणं विद्यते। अवयवादि स्वरूपाणामपि निरूपणं तत्र विद्यते। पंचमाध्यायस्य प्रथमान्निके जातेः भेदं वा जातेः जो हि भेदः दृश्यते तेषां भेदतत्त्वानाम् एव विवेचनं पंचमाध्यायस्य प्रथमान्निके विद्यते। एवंच अर्थात् जाते लक्षणं भवति साधर्म्य वैधर्म्याभ्यां प्रत्यवस्थानं जाति भवति। सा च जाति एकात्मिका बहुविधात्मिका वा इति संशयं मनसि निधाय तत्र जाते बहुविधात्मकत्वं लक्षणपुरस्सरं सूत्रकारैः तत्र उपस्थापितम्। एवंच पंचमाध्यायस्य द्वितीयान्निके निग्रहस्थानस्य जो हि भेदः विद्यते तस्य भेदस्य प्रतिज्ञापूर्वकं निर्वचनं तेषां भेदानामपि स्वरूपनिर्वचनं सूत्रकारैः अख्यपादैः तत्र कृतं। संशयपरीक्षणं संशयस्य किं कारणं किं तस्य स्वरूपम् इत्येवं विचारः। प्रमाणचतुष्टयं प्रत्यक्षानुमानोपमानशब्दाः। आत्मादिप्रमेयचतुष्टयं आत्मशरीरेन्द्रियार्थः। प्रवृत्त्यादिप्रमेयषटकं प्रवृत्तिदोषप्रत्यभावफलदुःखापवर्गाः विद्यन्ते। एतेषां विवेचनं यथायथं तत्र पंचाध्यात्मग्रन्थस्य तत्तद् अन्निकेषु विवेचनं विद्यते। तत्र अन्निकस्थानां प्रकरणानां परिचयः। तत्र पंचाध्यात्मकेषु सूत्रग्रन्थेषु आदिमाध्यायः प्रथमाध्यायः तत्रापि प्रथमान्निकं विद्यते। तत्र यानि प्रकरणानि सन्ति तेषां स्वरूपम् ईदृशं विद्यते। अभिधेय प्रयोजन संबंध प्रतिपादनाय तत्र सूत्रद्वयम् उपस्थापितं। प्रमाणलक्षणस्य वा प्रमाणस्वरूपस्य विवेचनाय सूत्रकारैः षट्सूत्राणाम् उल्लेखः कृतः। प्रमेयलक्षण निर्वचनाय तत्र 14 सूत्राणाम् उल्लेखः कृतः। न्यायपूर्वांग लक्षण प्रतिपादनाय सूत्रत्रयस्य उल्लेखः कृतः। न्यायाश्रय सिद्धांत स्वरूप प्रतिपादनाय षट्सूत्राणाम् उल्लेखः कृतः। न्यायस्य स्वरूप प्रतिपादनाय 8 सूत्राणाम् उल्लेखः कृतः। न्यायोत्तरांग लक्षण प्रतिपादनाय सूत्रद्वयस्य प्रतिपादनम् आचार्यैः सूत्रकारैः अख्यपादगौतमैः प्रतिपादितम्। एतत् सर्वं तत्र संकेतमाध्यमेन अस्माभिः प्रतिपादितः। तत्स्वरूपतः शास्त्रस्य अस्य अभिधेयः प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय बाद जल्प वितंडा हित्वाभाषा षोडश पदार्थाः सन्ति। प्रयोजनम् अर्थात् न्यायशास्त्रस्य यत् प्रयोजनं भवति तदेव मुख्यं प्रयोजनम् अपवर्गः। अर्थात् अपवर्गस्य प्राप्ति कथं भवितुमर्हति तस्य चर्चा अत्र बृहद्रूपेण विस्तृतरूपेण वर्तते। समेषां दार्शनिकानाम् एकमेव लक्ष्यं भवति संसार दुःखात् कथं मुक्ति प्राप्तुं शक्यते। तदेव लक्ष्यम् अत्रापि न्यायदर्शनेऽपि वर्तते। सांसारिक दुःखादीनां निवृत्तिर्भवेत् तदनन्तरं च मोक्षस्य प्राप्ति भवेत् यत्र च पुनः दुःखस्य आविर्भावो भवितुं नार्हति। तादृशं चरमलक्ष्यं मोक्ष एव अत्र न्यायदर्शनस्य प्रयोजनं विद्यते। तयोः सम्बन्धः पदार्थतत्त्वज्ञानेन आत्मतत्त्वज्ञानं तथा मिथ्याज्ञान निवृत्तिः तथा दोषनिवृत्तिः तथा प्रवृत्तिविरहः तथा जन्माभावः तथा दुःखानाम् आत्यन्तिक निवृत्ति अपवर्गः। यत् प्रयोजनं नैयायिकानां विद्यते अपवर्गः तस्य अपवर्गस्य कथं प्राप्ति भवितुम् अर्हति इति जिज्ञासायां तत्र सूत्रकारे उक्तं
पदार्थतत्त्वज्ञानान् मोक्ष साक्षात् भवितुं नार्हति अपितु पदार्थतत्त्वज्ञानेन मिथ्याज्ञानस्य निवृत्तिः, मिथ्याज्ञाननिवृत्तौ च दोषज्ञानस्य निवृत्तिः, दोषज्ञाननिवृत्तौ सति प्रवृत्तेनाशः, प्रवृत्तिनाशे सति जन्मनाशः, जन्मनाशे सति एकविंशत्यात्मक दुःखस्य निवृत्ति भवति। अतः आत्यंतिक दुःख निवृत्तिरेव मोक्षः। तत्रापि सूत्रद्वयं तैः प्रतिपादितं दुःख जन्म प्रवृत्ति दोष मिथ्या ज्ञानानाम् उत्तरोत्तरापाय तदनन्तरापायत अपवर्गः तदत्यंत विमोक्ष अपवर्गः। अर्थात दुःखानाम् आत्यंतिक निवृत्ति मोक्ष भवतीति नैयायिकानां सिद्धांत विद्यते। प्रमाणानि तत्र चतुर्विधानि सन्ति। प्रत्यक्षानुमान उपमान शब्द भेदात् प्रमेयमपि द्वादशविधं विद्यते। तथा च सूत्रम् आत्मशरीरेन्द्रियार्थ बुद्धि मन प्रवृत्ति दोष प्रत्यभाव फल दुःखापवर्गास्तु प्रमेयम्। अर्थात आत्मा शरीरम इंद्रियम अर्थ बुद्धि मनः प्रवृत्ति दोषः प्रत्यभाव फलम दुःखम अपवर्ग इति द्वादश प्रकारकं प्रमेयं न्यायशास्त्रे विद्यते। न्यायस्य पूर्वांगत्वेन संशयस्य प्रयोजनस्य दृष्टान्तस्य च पदार्थत्रयस्य ग्रहणमत्र भवितुमर्हति। न्यायाश्रयत्वेन सिद्धान्तस्य अर्थात सिद्धांत न्यायमते चतुर्विधः सर्वतंत्र प्रतितंत्र अधिकरण अभ्युपगमभेदेन चतुर्विधः भवति। तेषां चतुर्विधानां सिद्धान्तानां न्यायाश्रयत्वेन अत्र प्रथमाध्यायस्य प्रथमान्निखे विवेचनं विद्यते। प्रतिज्ञा हेतु उदाहरण उपनय निगमनानां पंचानां अवयवानां समुदायः न्यायो भवति। एतेषां पंचानां अवयवानां समुदायत्वेन जो हि न्यायस्य अवधारणा विद्यते तस्य न्यायस्य स्वरूपमपि प्रथमाध्यायस्य प्रथमान्निके विवेचितं विद्यते। न्यायस्य उत्तरांगत्वेन तर्क निर्णय रूप पदार्थद्वयस्य विवेचनमपि प्रथमाध्यायस्य प्रथमान्निके विद्यते। एतेन अस्माभिः ज्ञातं प्रथमाध्यायस्य प्रथमान्निके विशेषतः सप्ततत्त्वानां विवेचनं विद्यते। प्रथमाध्यायस्य द्वितीयान्निके तत्त्वचतुष्टयं विद्यते। कथालक्षणं हेत्वाभासलक्षणं छललक्षणं जातिनिग्रह स्थानलक्षणं विद्यते। तत्र कथालक्षण प्रसंगे सूत्रत्रयस्य उपपादनं महर्षिभिः कृतं। हेत्वाभासलक्षण स्वरूप निर्वचनावसरे षट्सूत्राणाम् उल्लेखः सूत्रकारैः कृतः। छलस्वरूप निर्वचनावसरे अष्टसूत्राणाम् उल्लेखः कृतः। जाति निग्रह स्थान स्वरूप निर्वचनावसरे सूत्रत्रयस्य सूत्रकारैः उल्लेखः कृतः। तत्र एवं ज्ञातव्यं प्रथमक्रमे अर्थात प्रथमाध्यायस्य द्वितीयान्निके यत् तत्त्वचतुष्टयं तैः उपपादितं तत्र प्रथमतत्त्वं यत् कथालक्षणं विद्यते तत्र कथालक्षणस्य स्वरूपनिर्वचनावसरे तैः कथायाः ये भेदाः सन्ति अर्थात कथा तत्र त्रिविधा भवति। वादजल्पवितण्डाभेदात् तत्र वादकथायाः जल्पकथायाः वितण्डाकथायाश्च प्रथमतत्त्वेन तत्र विवेचनं विद्यते। न्यायशास्त्रे पंचहेत्वाभासाः सन्ति। तथा च सूत्रकारैः तत्र उक्तं सभ्यविचारविरुद्ध प्रकरणसम साध्यसमकालातीताः हेत्वाभासा इति यत् सूत्रं तैः उद्घोषितं तेषां पंचहेत्वाभासानां तत्र उपस्थापनं तैः द्वितीयतत्त्वरूपेण प्रथमाध्यायस्य द्वितीयान्निके उपस्थापितं। तत्र हेत्वाभासाः पंचविधाः भवन्ति। सभ्यविचार विरुद्ध प्रकरणसम साध्यसम कालातीताश्चेति। एवञ्च तृतीयतत्त्वरूपेण छलस्य स्वरूपनिर्वचनं तैः कृतं। तत्र न्यायशास्त्रे त्रिविधं छलं भवति। वाक्छलं सामान्यछलं उपचारछलं चेति। तेषां छलत्रयाणामपि तृतीयतत्त्वरूपेण प्रथमाध्यायस्य द्वितीयान्निके तैः उद्घोषितम्। एवञ्च जातिः अर्थात साधर्म्य वैधर्म्याभ्यां
प्रत्यवस्थान रूपा या जाति विद्यते अथवा जाति रूपो जो ही पदार्थ विद्यते सा च जाति चतुर्विंशति विधा विद्यते तासां जातीनाम् एवंच द्वाविंशति प्रकारकं यद निग्रहस्थानं भवति विप्रतिपत्ति अप्रतिपत्तिश्च निग्रहस्थानं तेषां भेदानां चतुर्थ तत्वरूपेण अत्र प्रथमाध्यायस्य द्वितीयान्निके विवेचनं विद्यते। एतदनन्तरं तु द्वितीयाध्यायस्य तत्त्वमत्र उपस्थाप्यते। तत्र द्वितीयाध्यायस्य प्रथमान्निके नवविधं तत्त्वं तत्र उपस्थापनं विद्यते। आदौ तु संशयपरीक्षायाः द्वितीयाध्यायस्य प्रथमान्निके निर्वचनं विद्यते। तत्र सप्तसूत्राणाम् उल्लेखः विद्यते। द्वितीयतत्त्वे प्रमाणसामान्य परीक्षायाः आलोचनं विद्यते। तत्र 13 सूत्राणि विद्यन्ते। तृतीये तु प्रत्यक्षपरीक्षायाः निर्वचनं विद्यते। तत्र 12 सूत्राणि विद्यन्ते। चतुर्थे अवयवीपरीक्षा विद्यते। तत्र 4 सूत्राणि विद्यन्ते। पंचमे अनुमानपरीक्षायाः अवसरः विद्यते। तत्र अनुमानपरीक्षायां सूत्रद्वयस्य उल्लेखः विद्यते। षष्ठे तावत् वर्तमानपरीक्षायाः विवेचनं विद्यते। तत्र 5 सूत्राणाम् उल्लेखः विद्यते। सप्तमे उपमानपरीक्षायाः विचारः विद्यते। तत्र 5 सूत्राणाम् उल्लेखः विद्यते। अष्टमे च शब्दसामान्यपरीक्षायाः निर्वचनं विद्यते। तत्र 8 सूत्राणाम् उल्लेखः विद्यते। नवमे च शब्दविशेषपरीक्षायाः आलोडनं विद्यते। तत्र 12 सूत्राणाम् उल्लेखः विद्यते। द्वितीयाध्यायस्य द्वितीयान्निके तावत् तत्त्वचतुष्टयं विद्यते। तथा प्रथमे तावत् चतुष्टयपरीक्षणं 12 सूत्रैः कृतं विद्यते। द्वितीये शब्दानित्यत्वस्य विचारः विद्यते। तत्र 27 सूत्राणाम् उल्लेखः विद्यते। तृतीये तावत् शब्दपरिणामस्य चर्चा विद्यते। तत्र 18 सूत्राणाम् उल्लेखः विद्यते। चतुर्थे च शब्दशक्तिपरीक्षायाः आलोडनं विद्यते। तत्र 12 सूत्राणाम् उल्लेखः अर्थात् चतुष्टयपरीक्षणावसरे चतुर्विधानि प्रमाणानि प्रत्यक्षानुमानोपमान शब्दाख्यानि एव उत ऐतिह्यम् अर्थापत्ति इत्यादीनि अतिरिक्त प्रमाणानि भवितुम् अर्हन्ति इति परिशीलनं तत्र सूत्रकारैः द्वितीयाध्यायस्य द्वितीयान्निके कृतम्। शब्दानित्यत्व विवेचनावसरे शब्दः वर्णात्मका ध्वन्यात्मका इति द्विधा भवति न्यायमते। तत्र वर्णानां नित्यत्वम् उपगच्छन्ति मीमांसकादयः। तेषां मीमांसकानां मतमपि अत्र अपाकरणं विद्यते। शब्दशक्तिपरीक्षावेलायां गवादिशब्दानां जातौ व्यक्तौ आकृतौ च शक्तिरस्ति इति एतेषां विषयाणां तत्र प्रतिपादनं विद्यते। अन्ततो गत्वा सिद्धान्तरूपेण जात्यवच्छिन्न व्यक्तौ शक्ति इति नैयायिकैः सूत्राभिमुखेन साधिता। यतो हि सूत्रकारैः तत्र सूत्रमुखेन प्रतिपादितं जात्याकृति व्यक्तयस्तु पदार्थ इति। तृतीयाध्यायस्य प्रथमान्निकस्य विचारः अत्र उपस्थाप्यते। तत्र तृतीयाध्यायस्य प्रथमान्निके 9 संख्याकानि प्रकरणानि तत्र विद्यन्ते। तत्र आदौ इन्द्रियव्यतिरिक्तता आत्मनः नाम आत्मनः शरीरादिव्यतिरिक्तत्वम् इन्द्रियव्यतिरिक्तत्वं तैः आदौ सूत्रत्रयेण अभिहितं। द्वितीये तु देहादिव्यतिरिक्तत्वम् आत्मन अस्ति इति सूत्रत्रयेण प्रतिपादितं। तृतीयाध्यायस्य प्रथमान्निके तृतीये च चक्षुरद्वैत निराकरणं विद्यते। चतुर्थे मनोव्यतिरेकत्व साधनं विद्यते। तत्रापि सूत्रत्रयं विद्यते। चक्षु अद्वैत निराकरणे तु 8 सूत्राणि विद्यन्ते। पंचमे तु आत्मनः नित्यत्व साधनं विद्यते। तत्र 9 सूत्राणाम् उल्लेखः विद्यते। षष्ठे तावत् शरीरपरीक्षायाः विचारः विद्यते। तत्र 5 सूत्राणाम् उल्लेखः विद्यते। सप्तमे इन्द्रियभौतिकत्वपरीक्षायाः अवसरः विद्यते। तत्र 20 सूत्राणाम् उल्लेखः विद्यते। अष्टमे तावत् इन्द्रियस्य नानात्व प्रतिपादनं विद्यते।
तत्र 10 सूत्राणाम् उल्लेखः। नवमे तावत् अर्थपरीक्षायावसरः, तत्र 12 सूत्राणाम् उल्लेखः सूत्रकारैः कृतः विद्यते। अनेन क्रमेण तृतीयाध्यायस्य प्रथमान्निके 9 प्रकरणानि सन्ति इति अस्माभिः निश्चप्रचं वक्तुं शक्यते। तत्र शरीरपरीक्षावेलायां शरीरमत्र पृथिवी जलादि नानाद्रव्यप्रकृतिकम् उत पृथ्वीमात्रप्रकृतिकम् इति परीक्ष्यते। इन्द्रियभौतिकत्वपरीक्षावेलायां चक्षुरादीन्द्रियाणि विषयीसम्बन्धं प्राप्य तत् प्रकाशयन्ति उत सम्बन्धप्राप्य एव तान् प्रकाशयन्ति इति परीक्षणं विद्यते। चक्षुरद्वैतनिराकरणवेलायां प्रतिपुरुषं चक्षु एकमेवेति पूर्वपक्षस्य निराकरणं विद्यते। इन्द्रियनानात्व विवेचनावसरे अत्र प्रतिपुरुषम् इन्द्रियम् एकमेवेति पूर्वपक्षं निराकृत्य इन्द्रियनानात्वम् अत्र उपस्थाप्यते। तृतीयाध्यायस्य द्वितीयान्निके तत्र 7 प्रकरणानि सन्ति। प्रथमे तावत् बुद्धे अनित्यत्व प्रसंगा विद्यते, यत्र तु 9 सूत्राणाम् उल्लेखः। द्वितीये क्षणभंगवादस्य निराकरणं विद्यते, तत्र 8 सूत्राणाम् उल्लेखः। तृतीये बुद्धे आत्मगुणत्व साधनं विद्यते, तत्र 24 सूत्राणाम् उल्लेखः। चतुर्थे बुद्धे उत्पन्नापवर्गीयत्वम् इति विषयस्य चर्चा विद्यते, तत्र 4 सूत्राणाम् उल्लेखः। एवञ्च पंचमे बुद्धे शरीरगुणव्यतिरेकत्व प्रतिपादनं विद्यते, तत्र 10 सूत्राणाम् उल्लेखः। षष्ठे मनपरीक्षाया निर्वचनं विद्यते, तत्र सूत्रचतुष्टयं विद्यते। सप्तमे अदृष्टनिष्पाद्यत्वस्य विवेचना विद्यते, तत्र 13 सूत्राणाम् उल्लेखः विद्यते। तत्र क्षणभंगवादे विशेषतः क्षणभंगवादः बौद्धाः स्वीकुर्वन्ति। तत्र क्षणभंगवादे पदार्थानां सर्वेषां क्षणिकत्वम् इति बौद्धमतस्य निराकरणमत्र क्रियते। बुद्धे आत्मगुणत्वं बुद्धिर्ज्ञानं तच्च मनसो धर्म इति सांख्यानां यद् मतमस्ति तस्य निराकरणं विद्यते। एवञ्च आत्मनो विशेषगुणः बुद्धिः इति व्यवस्थाप्यते। बुद्धे आशुविनशित्वमत्र व्यवस्थाप्यते। मनपरीक्षावेलायां प्रतिपुरुषं मनसा एकत्वम् अणुत्वं च अत्र संस्थाप्यते। अदृष्टनिष्पाद्यत्व निर्वचनावसरे शरीरोत्पत्तौ दृष्टकारणात् अतिरिक्तस्य अदृष्टस्य अपेक्षाया निरूपणमत्र अस्माभिः तृतीयाध्यायस्य द्वितीयान्निके कृतं। तत्र चतुर्थाध्यायस्य प्रथमान्निके 13 प्रकरणानि सन्ति। तत्र प्रथमे प्रवृत्तिदोषसामान्यपरीक्षाया निर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। द्वितीये दोषत्रैरास्यस्य विवेचनं विद्यते, तत्र 7 सूत्राणाम् उल्लेखः। तृतीये प्रत्यभावपरीक्षाया अवसरः, तत्र 4 सूत्राणाम् उल्लेखः। चतुर्थे शून्यता उपादानं विद्यते, तत्र 5 सूत्राणाम् उल्लेखः। पंचमे ईश्वरोपपादनं विद्यते, तत्र सूत्रत्रयस्य उल्लेखः। षष्ठे आकस्मिकत्वस्य निर्वचनं विद्यते, तत्र सूत्रत्रयस्य उल्लेखः। सप्तमे सर्वानित्यत्वनिराकरणं विद्यते, तत्र 4 सूत्राणाम् उल्लेखः। अष्टमे सर्वानित्यत्वनिराकरणं विद्यते, यत्र 5 सूत्राणाम् उल्लेखः। नवमे सर्वपृथक्त्वनिराकरणं विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। दशमे सर्वशून्यतायाः निराकरणं विद्यते, तत्र सूत्रचतुष्टयस्य उल्लेखः। एकादशे संख्यैकान्तवादस्य उपस्थापनं निराकरणं च विद्यते, तत्र सूत्रत्रयस्य उल्लेखः। द्वादशे फलपरीक्षा विद्यते, तत्र फलपरीक्षायां 10 सूत्राणाम् उल्लेखः। त्रयोदशे अपवर्गपरीक्षाया अवसरः, तत्र अपवर्गपरीक्षावेलायां 10 सूत्राणाम् उल्लेखः विद्यते। यथायथं सूत्रकारे तत्र सूत्राणाम् अभिधानं कृतं। तत्र एवम् अवधातव्यं, दोषत्रैरास्यमिति कथनेन दोषाणां त्रयराशयः पक्षः, रागपक्षः, द्वेषपक्षः, मोहपक्षः इति। तत्र आद्य कामो मत्सरः स्पृहा तृष्णा लोभः इति। द्वितीयपक्षः क्रोध असूया द्रोह अमर्ष इति। तृतीयपक्षः मिथ्याज्ञानं विचिकित्सा मानो मदः प्रमाद इति। शून्यतोपपादनवेलायाम् अभावाद् भावोत्पत्तिः यथा बीजनाशाद् अंकुरोत्पत्ति इति बौद्धमतस्य निराकरणमत्र विद्यते।
संख्यैकान्तवाद निर्वचनावसरे सर्वम् एकं ब्रह्मैव सर्वं द्वेधा नित्यानित्यभेदात् सर्वं त्रेधा ज्ञाता ज्ञानं ज्ञेयम् इत्यादयः पक्षात्र अपाक्रियन्ते। फलपरीक्षायां कर्मणां फलं भवति न वा इति मनसि निधाय तस्य परीक्षा अत्र कृता विद्यते। अपवर्ग परीक्षा वेलायां ऋणत्रयस्य अपाकरणाय कर्मणाम् अवश्य करणीयत्वात् अपवर्ग एव न घटते इत्यादि शंकाः पूर्वपक्षरूपेण उपस्थापिता। तदनन्तरं तासां शंकानामपि निराशा विद्यते। तत्र चतुर्थाध्यायस्य द्वितीयान्निके वस्तुतः 6 प्रकरणानि विद्यन्ते। प्रथमप्रकरणे तत्त्वज्ञानोत्पत्तेः विचारः विद्यते। तत्र सूत्रकारे सूत्रत्रयस्य उल्लेखः कृतः। द्वितीयप्रकरणे अवयवावयविनौ विचारः विद्यते। तत्र 14 सूत्राणाम् उल्लेखः। तृतीयप्रकरणे निरवयवत्वस्य विचारः। तत्र 8 सूत्राणाम् उल्लेखः। चतुर्थप्रकरणे बाह्यार्थभङ्गनिराकरणं विद्यते, यत्र 12 सूत्राणाम् उल्लेखः। पंचमे तावत् तत्त्वज्ञानविवृद्धिः विद्यते। तस्य स्वरूपनिरूपणावसरे अर्थात तस्याः स्वरूपनिर्वचनावसरे 12 सूत्राणाम् उल्लेखः कृतः। एवञ्च षष्ठप्रकरणे तत्त्वज्ञानपरिपालनम् इति विषयम् उरधिकृत्य अत्र चर्चा विद्यते, यत्र सूत्रद्वयं विद्यते। एवञ्च अवयवावयविनौ यदु अस्माभिः प्रतिपादितं तत्र अवयवानां समुदाय एव अवयवी नातिरिक्त इति बौद्धमतस्य निराकरणमत्र विहितं विद्यते। निरवयवत्वम् अर्थात् परमाणु अवयवो नास्ति इति प्रतिपादनमत्र विहितं विद्यते। बाह्यार्थभङ्ग निराकरणावसरे स्वप्नवत् प्रपञ्च मिथ्या इति पूर्वपक्षवादिनां मतम् अत्र निराकृतं विद्यते। तत्त्वज्ञानविवृद्धिवेलायां आत्मतत्त्वज्ञानस्य उत्पत्ति हेतु समाधि विशेषस्य अभ्यासः एवं जमनियमौ अध्यात्मविधिश्च तत्र अहिंसा सत्य आस्तेय ब्रह्मचर्य अपरिग्रह जमा शौच संतोष तपा स्वाध्याय ईश्वर प्रणिधानानि नियमः प्राणायाम प्रत्याहार ध्यानं धारणेति अध्यात्मविधि ज्ञानग्रहणाभ्यास निरतैः गुरुशिष्य सब्रह्मचारिभिः सह संवादोपि तत्त्वज्ञान हेतुः। तत्त्वज्ञान परिपालनं बीजप्रहरस्य संरक्षणार्थं कंटकशाखा अवरणम् इव तत्त्वज्ञान निर्णयस्य संरक्षणार्थं जल्पवितण्डा च उपयुज्यते नान्यथा। तत्र पंचमाध्यायस्य प्रथमान्निके 17 प्रकरणस्य उद्धरणं प्रदत्तं, यत्र पंचमाध्यायस्य प्रथमान्निके केवलं तु जातिभेदानामेव विवेचनं विद्यते। तत्र प्रथमप्रकरणे साधर्म्य वैधर्म्य समजाति नाम एव स्वरूपं निर्वचनं विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। एवञ्च द्वितीय प्रकरणे उत्कर्ष समाधि जाति षटकस्य परिचयः विद्यते, तत्रापि सूत्रत्रयस्य उल्लेखः। तृतीये प्राप्त्य प्राप्ति समजातीनाम् उल्लेखः विचार विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। चतुर्थे प्रसंग प्रतिदृष्टान्त समजाति इति विषय विचाराय सूत्रत्रयस्य उल्लेखः। अनुत्पत्ति समजातेः स्वरूप निर्वचनावसरे सूत्रद्वयस्य उल्लेखः पंचमे प्रकरणे सूत्रकारैः कृतः। षष्ठ प्रकरणे संशय समजातेः स्वरूपं विवेचितं, यत्र सूत्रद्वयस्य उल्लेखः विद्यते। सप्तम प्रकरणे प्रकरण समजातेः स्वरूप विवेचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। अष्टमे प्रकरणे हेतु समजातेः स्वरूप निर्वचनं विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। नवमे च अर्थापत्ति समजातेः स्वरूपं विवेचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। दशम प्रकरणे अविशेष समजातेः स्वरूप निर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। एकादश प्रकरणे उपपत्ति समजातेः स्वरूप निर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। द्वादश प्रकरणे उपलब्धि समजातेः स्वरूप निर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। त्रयोदश प्रकरणे अनुपलब्धि समजातेः स्वरूप निर्वचनं विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। अनित्यत्व समजातेः स्वरूप निर्वचनाय चतुर्दश प्रकरणे सूत्रकारैः सूत्रत्रयस्य उल्लेखः कृतः। एवञ्च नित्य समजातेः स्वरूप निर्वचनाय
पंचदश प्रकरणे सूत्रद्वयस्य कार्यसमजातेः स्वरूपनिर्वचनाय 16 प्रकरणे सूत्रद्वयस्य 17 प्रकरणे षट्पक्षिरूपकथाभासस्वरूपनिर्वचनाय पंचसूत्राणाम् उल्लेखः सूत्रकारैः विहितः। तत्र इदमपि ज्ञातव्यं षट्पक्षी शब्द अनित्यः प्रयत्नानन्तरिकत्वात् इति स्थापनावादिना प्रथमपक्षः, तत्र प्रयत्नकार्यानेकत्वात् कार्यसम इति दूषणवादिनः प्रतिषेधहेतुना द्वितीयपक्षः, स च प्रतिषेध इत्युच्यते। तस्य अस्य प्रतिषेधोऽपि समानदोष इति तृतीयपक्षः, स च विप्रतिषेध इति उच्यते। तयोः प्रतिषेध विप्रतिषेधयोः अपि समानदोषः अनेकान्तिकत्वमिति चतुर्थपक्षः। द्वितीयपक्षस्य दोषम् अभ्युपेत्य तृतीयपक्षे समानं दूषणं प्रसज्यतो दूषणवादिनः मतानुज्ञा प्रसज्यते इति पंचमपक्षः। यथा परस्य प्रतिषेधं सदोषम् अभ्युपेत्य प्रतिषेध विप्रतिषेधयोपि समानो दोषः मतानुज्ञा प्रसज्यते, तथा स्थापनं सदोषम् अभ्युपेत्य प्रतिषेधोपि समानदोषं प्रसजतो मतानुज्ञा प्रसज्यते इति अयं षष्ठपक्षः। पंचमाध्यायस्य द्वितीयान्निके तावत् 7 प्रकरणानां विवेचनं विद्यते। यत्र प्रथमप्रकरणे प्रतिज्ञाहेत्वन्यत्राश्रित निग्रहस्थान पंचकस्य निर्वचनं विद्यते, तत्र 6 सूत्राणाम् उल्लेखः विद्यते। द्वितीयप्रकरणे प्रकृतोपयोगी वाक्यार्थ प्रतिपत्ति फलशून्य निग्रहस्थान चतुष्टयस्य विचार विद्यते, यत्र सूत्रकारी सूत्रचतुष्टयस्य उल्लेखः कृतः। तृतीये प्रकरणे स्वसिद्धान्तानुरूप प्रेगाभास निग्रहस्थान त्रयस्य उल्लेखः विद्यते, यत्र सूत्रत्रयस्यापि उल्लेखः। चतुर्थे च पुनरुक्त निग्रहस्थानस्य निर्वचनं विद्यते, यत्र सूत्रद्वयस्य उल्लेखः। पंचमे तावत् उत्तरविरोधि निग्रहस्थान चतुष्टयस्य विवेचनं विद्यते, यत्र सूत्रचतुष्टयस्य उल्लेखः। षष्ठ प्रकरणे दोषनिरूप्य मतानुज्ञादि निग्रहस्थान त्रयस्य विचार विद्यते, यत्र सूत्रत्रयस्य उल्लेखः। सप्तमे प्रकरणे कथकान्योक्ति निरूप्य निग्रहस्थान द्वयस्य उल्लेखः, यत्र सूत्रद्वयस्यापि उल्लेखः सूत्रकारैः कृतः। वस्तुतः प्रतिज्ञाहेत्वन्यत्राश्रितानि निग्रहस्थानानि पंच भवन्ति। प्रतिज्ञाहानि, प्रतिज्ञान्तरं, प्रतिज्ञाविरोधः, प्रतिज्ञासन्न्यास हेत्वन्तरं चेति। प्रकृतोपयोगी वाक्यार्थ प्रतिपत्ति फलशून्यानि निग्रहस्थानानि 4 भवन्ति। अर्थान्तरं, निरर्थकम्, अभिज्ञातार्थम्, अपार्थकमिति। स्वसिद्धान्तानुरूप प्रयोगाभास निग्रहस्थानानि 3, अप्राप्तकालं न्यूनम् अधिकमिति। पुनरुक्तमिति निग्रहस्थानम् उत्तरविरोधि निग्रहस्थानानि 4, अननुभासनम्, अज्ञानम्, अप्रतिभा, विक्षेप इति। दोषनिरूप्यानि मतानुज्ञादीनि निग्रहस्थानानि 3, मतानुज्ञा, पर्यनुजोज्योपेक्षणं, निरनुजोज्यानुयोग इति। कथाकन्योक्ति निरूप्यं निग्रहस्थानद्वयम् अपसिद्धान्त हेत्वाभास इति। अनेन क्रमेण अस्माभिः जो हि सूत्रग्रंथ अवलोकितः, तत्र वस्तुतः पंचाध्याया विद्यन्ते। तत्र अन्निकेषु बहूनि प्रकरणानि सन्ति। तत्र कानि कानि तत्त्वानि विवेचितानि सन्ति, कस्मिन् कस्मिन् प्रकरणे केषां केषां तत्त्वानां विवेचनं विद्यते। तत्र प्रथमाध्यायस्य प्रथमान्निके कियन्ति प्रकरणानि सन्ति, प्रथमाध्यायस्य द्वितीयान्निके कियन्ति प्रकरणानि सन्ति, तत्र च के विषयाः सन्ति, अर्थात केषां केषां विषयानां कस्मिन् कस्मिन् प्रकरणे निर्वचनं विद्यते, तत्सर्वम् अत्र अस्माभिः द्वितीय पाठे अस्माभिः न्यायदर्शनं न्यायसूत्रग्रन्थं मनसि निधाय तत्र प्रतिपादितानाम् अध्यायानाम् अध्यायेषु आन्निकानाम् आन्निकेषु प्रकरणानां विवेचनम् अत्र उपस्थापितम्। एतत् सर्वम् अत्र उपस्थाप्य अत्रैव विरमामि। धन्यवादः। नमो नमः।